रामरावणयोः मध्ये घोरयुद्धम् अभवत् रामः यावद्वारं रावणस्य शिरच्छेदनं करोति तावद्वारं रावणस्य नूतनशिरांसि उत्पद्यन्ते तदा विभीषणः रामम् उक्तवान् रावणस्य हृदये अमृतभाण्डम् अस्ति तत् यथा भिन्नं भवति तथा प्रहारं करोतु इति रामः ब्रह्मास्त्रेण तथा कृत्वा रावणस्य शिरच्छेदनं कृतवान् रावणः मृतः लङ्कायां दुष्टानां शासनं समाप्तं धर्मात्मा विभीषणः राजा अभवत् रावणकुम्भकर्णयोः मरणेन जयविजययोः द्वितीयं जन्म समाप्तम् सीता अशोकवनतः रामस्य पुरतः आगतवती तदा रामः ताम् उक्तवान् सीते दुष्टाः सर्वे शिक्षिताः मया कर्तव्यं कृतम् रावणः भवतीम् आनीय लङ्कायां स्थापितवान् एतादृशीं भवतीम् अहं कथं स्वीकरोमि अतः भवती यथा इच्छति तथा करोतु इति सीता तत्र स्थितान् प्रार्थितवति अत्रैव एकस्य अग्निगुण्डस्य निर्माणं कुर्वन्तु इति अग्निकुण्डं निर्मितम् सीता रामं नमस्कृत्वा अग्निप्रवेशं कृतवती ज्वालामध्ये अग्निदेवः प्रत्यक्षः अभवत् सः विकसितपद्मं इव सीताम्

तया सह अयोध्यां गच्छतु इति रामः विशाले पुष्पविमाने उपविश्य सर्वैः सह अयोध्याम् गतवान्